ॐ अथ श्री सदाशिवध्यानम्। ॐ डिं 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 कथडिम्बडिम्बडमरूपाणौ सदाय शवये पुं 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 कथसर्पजालहृदयं गङ्गं च घण्टारवम् वं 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 कथवं वं वहनं कारुण्यपुण्यपरम् भं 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 कथभं भं नयनं ध्यायेत् शिवं शङ्करम् यावत् तोयधरा धरा धर धरा धारा धरा भूधरा यावत् चारु सुचारु चारु चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यशः।